दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। ओं प्रथमचरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। अथ ध्यानम्। खड्गं चक्रगदेषु चापपरिघां चोलाम्भुशुण्डीं शिरः शङ्खं सन्ददधिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मात्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनु कत्यतिष्ठमा निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मनमन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूस्तमस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजः पुत्रा निबौरुषान् बभूवुः शत्रवो भूपा कौला विध्वंसिनस्तदा तस्य तैरभवयुद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कूला विध्वंसभिर्जितः ततः स्वापुरमाज्ञातो निजदेशाधिपो भवत आक्रान्तः स महाभागस्तैस्तदा प्रबलारभे अमार्त्यैर्बलिभिर्दुष्टै दुर्बलस्य दुरात्मभिः कोशो बलं चापि हतं तत्रापि स्वपुरे ततो मृगया व्याजेन हतस्वाम्या स भूपति एकाङ्की हयमारुह्य जगान गहनं वनं स तत्रा सममद्राक्षद्विजवर्यस्य वेदसा प्रशान्तः सापदाकर्ण मनुष्योपशोभितं तस्थौ कञ्चिस्तकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तथा तत्र ममत्वात् कृष्टचेतनः मतपूर्वैः पालितं पूर्वं मया हीनं पुरं हि तदा मदभृत्यैस्तैः सद्भृत्यैः धर्मतः पाल्यते न वा न जानो स प्रधानो मे शूरहस्ते सदा मम वैरिवशं याता कान् भोगानुपलप्स्यते ये ममानुगतां नित्यं प्रसादधनभोजनै अनुवृत्तिं धुवन्त्यद्य कुर्वन्त्यन्यमहे व्रताम् असम्यग्व्ययशीलस्ते कुर्वद्भिः सततं व्ययं सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यं च सततं चिन्तयामास पार्थिवः तत्तविप्रासमाभ्यासी वैश्वमीकं ददर्शत स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः ससूक इव कस्मात्त्वं दुर्मना इव लक्षसे इत्याकर्णवचत्तस्य भूपते प्रणियोदितं प्रत्योवाच तं वैश्य प्रत्ययावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धन्नां कुले पुत्रदारे निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनर्दारे पुत्रैरादाय मे धनं वनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्य पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च धाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वित्ता दुर्वित्ता किं न मे सुता राज उवाच यैनिरस्तो भवाल्लुब्धे पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहामनवदनाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न वदनाति मम निष्ठुरतां मनः यैः सन्त्यज्य प्रश्नेऽहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिं तेषेषु मे मनः किमेतन्नामि जानामि जान्नन्नपि महामति यत्प्रेव प्रौढं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते निःश्वासो धर्मनश्चं च जायते करोमि किन्यन्मनस्तेषु प्रीतिष्ठु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्रौ तं मुनिः समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तूतौ यथान्यानं यथार्यं तेन संविदम् उपविष्टौ कथा काश्चिच्चक्रतु वैश्वपार्थिवौ राज उवाच भगवस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तथा
दुःख्याय मे मनसा स्वचिन्तायत्ततां विना मम त्वं गतराजस्य राजङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमः अयं च निकटः पुत्रै दारै भृत्यैर्दोग्जितः स्वजनेन सत्यक्तस्तेषु हार्दिं तथाप्यति एवमे सतदाहं च द्वावप्यन्त्यन्तदुःखितौ दृष्टदोषे विषये मत्वा कृष्टमानसौ तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि ममाश्च च भवेत्तेषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समंसस्य जन्तो विषयगोचरे विषयश्च महाभागा याति चैवं पृथक् पृथक् दिग्बान्धः प्राणिना कश्चिद्दात्रा वन्दा सदा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजाः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षे मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यस्ततोभयो ज्ञानेऽपि सति पश्चेता पतङ्गाक्षावचक्षुषो कणमोक्षादृतान्मोहा पीड्यमानान्नपि क्षुधा मानुषा मनुजव्याघ्रासाभिलाषा सुतां प्रति लोभात् प्रत्युपकाराय नन्वेतां किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिता महामाया हरश्चय्या तया सम्मुह्यते जगत ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाया महामाया प्रयश्यते तया विसृज्यते विश्वं जगति च चराचरं सैषा प्रसन्ना वरदां नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुर्भूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरीश्वरी राजौवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्यास्य किन्दुजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्त्वो ब्रह्मविदाम्बर ऋषिरौवाच नित्ये उषा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उदपन्येते तथा लोके सा नित्यापि विधीयते योगनिद्रां यथा विष्णो जगति कारणविकृते आस्तीर्यसेज भजत कल्पान्ते भगवान् प्रभो तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्मणोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः ईशितो ब्रह्मा प्रजापतिः दृष्ट्वा द्वावसुरौ चोग्रौ प्रसुस्तं च जनार्दनं तुष्टाव योगनिद्रां तामेकाग्रह हृदय स्थितः विबोधनार्थाय हरिर्हरिनेत्रकृतालयं विश्वेश्वरीं जगद्धात्रीः संहारकारिणीं निद्रां भगवते विष्णोरतुलां तेजसप्रभो ब्रह्म उवाच त्वं स्वाहा त्वं सदातुं हि वसत्कारः स्वरात्मिका सुधातुमक्षरे नित्रे त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धारते विश्वत्ते तत्सृज्यते जगता त्वयैतत्पाल्यते देवी तपस्यन्ते च सर्वदा विशिष्टौ शिष्टरूपा च स्थितरूपा च पालने तथा सहन्ति रूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभावनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्त्वं ह्यस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वशान्ति शान्तिरेव च खड्गनी शूलनी घोरा गतनी चक्रणी तथा शङ्कनी चापणी बाणा भुसुण्डी परिगायुधा सौम्या सौम्यतरा शेषा सौम्यभ्यस्ततु सुन्दरी परापरायणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिदस्तु सततत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किम् ईस्तूयसे तदा यया त्वया जगत् सृष्टा जगत् पात्यति यो जगत् सोपनिद्राम्बसंनीतः कस्त्वां स्तुतमहेश्वरा विष्णोः शरीरे ग्रहणामहमीशान एव च कारितास्ति यतुस्तस्त्वां कः स्तोतं शक्तिमान् भवेत् सा त्वत्तं प्रभावय स्वैरुदारय देवि संसुतां मोहयितौ दुरादरथा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामुच्यतो लघो बोधस्य कृतामन्ता हन्तुं मेदौ महासुरौ ऋषिरौवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोर्प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्राश्च नासिका बाहो हृदयेभ्यस्ततो रथा निर्गम्य दर्शने तस्थो ब्राह्मणो व्यक्तजन्मनः उत्तस्तौ जगन्नाथस्तया मुक्तो जनार्दनः ईकारणवे हि शयना तथा सा दृश्ये च तौ मधुकैटभौ दुरात्मानावती वीरपराक्रमौ क्रोधरक्ते छड़ा वक्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरि पंचवर्चसहस्राणि बाहुप्रहारणयो विभो तावप्यन्तिमलोन्मन्तो महामाया विमोहितो उक्तवन्तो वरस्मन्तो वरितामिति केशवं
श्रीभगवान् उवाच भवेतामद्य मे तुष्टो मम वधुवाहुहावपि किमन्नेन वरेणात एतावर्धिव्रतं मम ऋषिरौवाच वञ्चिताभ्यामिति ददा सर्वमापोमयं जगदा विलोक्यताभ्यां गदितो भगवान् कमलेक्षणा आवां जह्नियत्तोर्वि सलिलेन परिप्लुता ऋषिरौवाच तथेतुक्ता भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छन्ये जगने शिरसेतयो एवमेषा समुत्पन्ना ब्रह्मणा संसृता स्वयं प्रभावमस्या देव्यास्तो भूयः शृणु वदामि ते ओम ऐं ओम जय जय मार्कण्डेय पुराणे सावर्णिके मनमन्तरे सत्याः सन्तु मम कामः ओम जगदम्बार्पणमस्तु।